नमस्काम्राय च अरुणाय च शङ्खाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे भताय च दूरे भताय च नमो अन्त्रे च गणीयते च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय च नमः शम्भवे च मयो भगे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च त्रिनेत्रशूलदानम् सत्यप्रभावदिव्यप्रकाशमण्डलस्वरूपमात्रम् निष्प्रपञ्चारि निष्कलङ्गो हरिजपूर्णबोधहम् सत्यगात्मा नित्यब्रह्मोह सुप्रकाशोऽहम् सच्चित्प्रमाणो शिवाय